दूर तम हो गया, रोशनी आ गई, यूं के जैसे हुआ है खुदा का करम। स्वागतम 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 स्वागतम। आप आए यहाँ खिल गए आज हम, आप आए यहाँ खिल गए आज हम। स्वागतम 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 स्वागतम। कैसे स्वागत करें ना समझ पाए हम, कैसे स्वागत करें ना समझ पाए हम। भाग्य पर देखिए कैसे इतराए हम, मन का पंछी उड़े और झूमे कदम। स्वागतम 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 स्वागतम। आप आए यहाँ खिल गए आज हम, आप आए यहाँ खिल गए आज हम। स्वागतम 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 स्वागतम। आप आए यहाँ है खुशी छा गई, आप आए यहाँ है खुशी छा गई, दूर तम हो गया, रोशनी आ गई, यूं के जैसे हुआ है खुदा का करम। स्वागतम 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 स्वागतम। आप आए यहाँ खिल गए आज हम, आप आए यहाँ खिल गए आज हम। स्वागतम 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 स्वागतम। कैसे स्वागत करें ना समझ पाए हम, कैसे स्वागत करें ना समझ पाए हम। भाग्य पर देखिए कैसे इतराए हम, मन का पंछी उड़े और झूमे कदम। स्वागतम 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 स्वागतम। आप आए यहाँ खिल गए आज हम, आप आए यहाँ खिल गए आज हम। स्वागतम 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 स्वागतम।
असर आपका हम सभी के लिए आ गए हैं स्वयं। स्वागतम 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 स्वागतम। आप आए यहाँ खिल गए आज हम, आप आए यहाँ खिल गए आज हम। स्वागतम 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 स्वागतम। ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्थिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दम्। भवतां समेषां विद्वद्धौरेयाणाम् अथ च अस्मिन् कार्यक्रमे समागतानां विभिन्नेभ्यः कोणेभ्यः राज्येभ्यः च समागतानां शुश्रूषूणां ये जिज्ञासुनां भवन्ति तेषां समेषां कृते अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थान पक्षतः राज्य पक्षतश्च अस्मिन् स्वामी श्री श्रीनिवासाचार्य स्मृति व्याख्यानमालायाम् अद्य वरूथिनी एकादश्यां शुभपुण्य पवित्र तिथौ स्वागतम् अभिनंदनं सभाजयामि। भवतां समेषां कृते मंगलम् इति। अद्य विशिष्ट व्याख्यानमालायां यः क्रमः निश्चितः वर्तते स क्रमः वर्तते नाट्यशास्त्रस्य वर्तमान संदर्भे का उपयोगिता वर्तते तदेव अधिकृत्य सर्वम् आचार्याः अस्माकं पुरस्तात् सन्ति, ते वक्ष्यन्ति। अस्य कार्यक्रमस्य ये संचालकाः सन्ति डॉक्टर रूपेंद्र कुमार तिवारी महोदयाः, संस्थानस्य सदस्याः सम्मुखे विराजन्ते, एतेषां सुस्वागतम्। संस्थानस्य ये अध्यक्षाः अस्माकं मार्गदर्शकाः आचार्य श्री नवीन कृष्ण शर्मा महाभागाः, तेषामपि सुस्वागतम् अभिनंदनम्। अन्येपि पदाधिकारिणः तत्तत् मंडलेभ्यः ये समागताः तेषामपि अभिनंदनम्। अस्माकम् अतिथयः अधुना आगच्छन्ति, अतएव आदौ अहं संचालकवर्यान् निवेदयामि अधुना संचालयन्तु सभामिति। आचार्याः तिवारी महोदयाः। ओम गंगा तरंग रमणीय जटा कलापम गौरी निरंतर विभूषित वाम भागम नारायण प्रियमनंगमदा वाराणसीपुरपतिं भजवीनाथ समारंभां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरु परम्पराम्। नमः सभाभ्यः सभापतिभ्यश्च इदं वदन् मोमुद्यते मे मनः यद् अद्य 82तमोत्तर ख्रीष्टाब्दे कालयुक्तनाम संवत्सरे अथ च एकादश्यां तिथौ
अद्यतनीया अस्माकं व्याख्यानमाला प्रचल्यमाना अस्ति। तत्र शीर्षकः यदस्ति विषयः तदपि उत्तमः वर्तते। मोदामहे तद् शीर्षकः नाट्यशास्त्रस्य समुपयोगिता वर्तमान संदर्भे इति अस्ति। तथा च इतोपि हर्षस्य विषयः यद् अद्यतन अस्माकं ये प्रवक्तारः सन्ति ते परंपरागत संस्कृताध्ययन केंद्रम महाराजा सयाजीराव विश्वविद्यालयात् बड़ोदरा गुजरात प्राध्यापका विविध शास्त्रेषु निष्णाताः सन्ति। विभागाध्यक्षाः अपि वर्तन्ते। तादृशाः विद्वांसः प्राध्यापकाः रामपाल शुक्लवर्याः सन्ति। तान् अहं भूयो भूयः प्रणमामि तथा च स्वागतं व्याहरामि। इतोपि अत्र ये विराजमानाः सन्ति विद्वांसः तेषामपि अहं भूयो भूयः अभिनन्दनं करोमि। अथ च इदानीं समयः अधिकः वयं न स्वीकुर्मः। साक्षात् अहम् अद्यतन यद् अस्माकं व्याख्यानमाला अस्ति तथा च अस्माकं यद् छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानं किं कार्यं करोति, अस्य उद्देश्यं किम् अस्ति, एतस्मिन् विषये सविस्तरेण वक्ष्यन्ति इदानीम् अस्माकं मित्रमणयः। अस्माकं छत्तीसगढ़ संस्कृत संस्थानस्य शिक्षा सेवा संस्थानस्य सचिववर्याः सन्ति। अस्माकं मित्रमणयः श्रीमन्तः धीमन्तः विद्यावारिधयः मनीषवर्याः सन्ति। तान् अहं प्रार्थये भवन्तः समागत्य अस्मान् अस्मिन् विषये समुद्बोधयन्तु इति। धन्यवादाः तिवारी महोदयाः। अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानं राज्ये संस्कृतस्य विकासाय, शास्त्र संवर्धन व्यवस्थापनाय, राज्ये बालानाम् अथ च छात्राणां समेषां सौकर्येण संस्कृत शिक्षायाः विकासः स्यात्, प्रबोधः स्यात्, तदर्थं सर्वथा संस्थानमिदं यतते। एतस्मिन्नेव क्रमे इयं व्याख्यानमालापि वर्तते। अस्यां व्याख्यानमालायां विविध विदुषाम् अत्र विषयाणां व्याख्यानं क्रमेण भवति। विशेषतः प्रायः सर्वे जानन्त्येव नाट्यशास्त्रस्य अधुना अस्माकं भारतस्य यः अवसरः वर्तते, यः कालः वर्तते, तस्मिन्नेव काले अधुना गिनीज बुक इत्यत्रापि नाट्यशास्त्रस्य स्थानं जातम् इति, गीता अथ च नाट्यशास्त्रस्य इति। एतत् सर्वम् अस्माकं कृते, समेषां कृते, अस्मदीयानां महान् कश्चन अवसरः वर्तते अयं कालः। तत्सर्वं मनसि निधाय अस्माकं संस्थानस्य ये पदाधिकारिणः सन्ति ते एवं निश्चितीकृत्य एवं विचारितवन्तः अस्मिन् विषयेपि व्याख्यानं भविता इति। अतएव अधुना अस्माकं पुरस्तात् गुजरात प्रदेशात् समुपस्थिताः आभासिक पटले विद्वांसः, परं गुरुणां गुरुः वर्तते, तादृशाः विद्वांसः वयं श्रोतुकामाः स्मः व्याख्यानं श्रोतुम्। अतएव अविलम्बेन अहं संचालक महोदयं प्रार्थयामि अग्रे सारयन्तु इति। नमस्काराः।
नमांसि भूयांसि। धन्यवादाः महोदयाः। इदानीं साक्षात् अहं प्रार्थये अस्माकं गुरुवर्यान्, प्राध्यापकान्, शुक्लवर्यान् आगत्य अस्मान् समुद्बोधयन्तु इति। अहं प्रार्थये श्रीमन्तः धीमन्तः प्राध्यापकाः रामपाल महोदयाः सन्ति, शुक्लवर्याः, तान् प्रार्थये आगत्य अस्मान् समुद्बोधयन्तु इति। ध्वनिः श्रूयते न वा महोदयाः? तेषामपि अहं स्वागतं व्याहरामि। इतोपि सन्ति अस्माकं विकास महोदयाः, रामा महोदयाः, रमा अस्ति इति वा मन्ये, क्षम्यताम्। इतोपि अस्माकं मित्रमणयः तथा च विद्वांसः आमुखपटल माध्यमेन विविध क्षेत्रेभ्यः समागताः सन्ति। इतोपि अस्ति अशोक महोदयः, इतोपि नाम अस्ति अत्र, प्रियंका भगिनी अस्ति। इतोपि सन्ति अस्माकं राजेश महोदयाः सन्ति। एतेषाम् इतोपि अस्माकं विद्यावारिधयः सुरेश महोदयाः सन्ति। एतेषां सर्वेषाम् अहं हृदयेन स्वागतं व्याहरामि। अस्तु, आगमिष्यन्ति। इतः पूर्वं यदि समयः विलम्बः चेत् अहं इतोपि विस्मरामि। अस्माकं मित्रमणयः सन्ति, श्री शिवेन्द्र चौबे महाभागाः सन्ति। तेषामपि अहं स्वागतं व्याहरामि। अस्तु, यद् शास्त्रपरम्परा वर्तते तस्य एव प्रवर्धनाय इतोपि विकासाय अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानं प्रयत्नरत वर्तते। अथ एतस्मादेव एतादृश सुष्ठु कार्यक्रमः अत्र प्रचलति। इदानीम् इतोपि विलम्बः अस्ति वा? श्रूयते? स्वागतम्। न तज्ज्ञानं न तच्छिल्पं न सा विद्या न सा कला न संयोगो न तत्कर्म नास्त्यस्मिन् यन्न दृश्यते। अस्माकं विश्वकोश रूपेण नाट्यशास्त्रस्य प्रतिष्ठा अस्ति। नाट्यवेदः अयं पंचमो वेदः। सर्वेभ्यो वेदेभ्यो विभिन्नानां तत्त्वानां समावेशं कृत्वा नाट्यवेदस्य सृष्टिः भरतमुनिना क्रियते। सर्वाः कलाः, सर्वाः विद्याः नाट्यवेदे एव समाहिताः। 36 अध्यायेषु विभक्तोऽयं नाट्यवेदः। वस्तुतस्तु नाट्य इत्यस्य कृते शास्त्रम् अथवा वेदः इत्यनयोः नामकरणं
किमर्थम्? नाट्य एव आवश्यकं वर्तते। केषां कृते? देवानां कृते। सर्वे देवाः एकदा ब्रह्मणः समीपं गच्छन्ति स्म। ते कथयन्ति, अस्माकं कृते क्रीडनकं देहि, अस्माकं कृते मनोरञ्जनस्य जनरञ्जनस्य साधनम् एव देहि। एव आगमनं भवति वा महोदयानां? वस्तुतस्तु नाट्यशास्त्रे अग्रे सारयन्तु। आमां नाट्यशास्त्रे तु अष्टौ नाट्ये रसाः स्मृता इति भरतमुनेः प्रतिज्ञा अस्ति। किमर्थम्? अष्टौ नाट्ये के रसाः? रसस्योद्भावना कथं? नाट्यशास्त्रस्य यदि परिचयः एव भविष्यति तदा प्रथमोऽध्याये नाट्योत्पत्तिः एव दृश्यते। नाट्योत्पत्ति नाम किम्? यथा मया एव उक्तं यत् देवाः ब्रह्मणः समीपम् एव गच्छन्ति, अनेन एव नाट्योत्पत्तिः भवति। भरतमुनिना एव नाट्यवेदस्य सृष्टिः क्रियते। किन्तु यदा नाट्यवेदस्य निर्माणं भवति, सर्वप्रथमं नाट्यवेदस्य शिक्षा कस्मै एव देया इति प्रश्नोपस्थितः। ये नाट्यवेद किसे सिखाया जाए? नाट्यवेद का निर्माण तो हो गया, पर इसकी शिक्षा किसे दी जाए? तदा भरतमुनिना उक्तं यत् देवेभ्यः एव शिक्षा देया। किन्तु ब्रह्मणा उक्तं यत् ब्रह्मणः न तु क्षम्यतां देवराज इन्द्रेण उक्तं यत् देवाः एव नाट्यवेदस्य शिक्षा योग्याः न। नाट्यवेदस्य शिष्यत्वेन देवाः एव न योग्याः वर्तन्ते। एतदर्थं देवेभ्यो नाट्यवेदस्य शिक्षा न देया। तर्हि केभ्यः? एतदर्थं ब्रह्मणा भरतमुनिः एव उच्यते यत् नाट्यवेदस्य शिक्षा भरतमुनेः शिष्येभ्यः शतपुत्रेभ्यः एव देया। भरतमुनि के 100 शिष्यों को नाट्यवेद की शिक्षा दी जाए। ये ब्रह्मा जी ने भरतमुनि से कहा कि आप अपने पुत्रों को नाट्यवेद की शिक्षा दें। इति प्रथमोऽध्याये वर्तते। अनन्तरं नाट्यवेदस्य कृते यानि यानि तत्त्वानि वर्तन्ते। सर्वप्रथमं नाट्यवेदस्य एव अभिनयाय वृत्तेः निर्माणं भविष्यति अथवा भवति। वृत्तेः कोऽर्थः? किं तात्पर्यं वृत्तेः? नायकस्य अथवा नायिकायाः व्यापारः एव वृत्तिः। नायकः अथवा नायिका या क्रियां कुर्वन्ति ताः वृत्तयः। सात्वती, आर्भटी, कैशिकी, भारती इति चतस्रः वृत्तयः। तर्हि एका एका वृत्तिः अभिनयेन एव सम्बद्धा। यथा सात्वती वृत्तेः सम्बन्धः सात्विक अभिनयेन अस्ति। आर्भटी वृत्तेः सम्बन्धः एव
आंगिक अभिनयेन भारतीवृत्तेः सम्बन्धः वाचिक अभिनयेन अस्ति, अभिनयेन सह अस्ति। तात्पर्यमिदं यत् वर्तमान समये यदि नाट्यवेदस्य नाट्यशास्त्रे 28 अध्यायात् 36 अध्यायपर्यन्तं संगीतकलायाः एव विषयः अस्ति। किं किं वर्तते महोदयानाम् एव आगमनं भवति वा? अग्रे सारयन्तु, उत्तमं। न इदानीं न आगता। आगच्छन्ति, ते आगच्छन्ति। आमाम्, अस्तु, अधुना अग्रे सारयन्तु महोदय, अग्रे सारयन्तु। विषयं सम्पूर्णं कुर्वन्तु इति प्रार्थये। तर्हि नाट्यवेदे एव किं किं वर्तते? यथा सर्वप्रथमं यदि वास्तुकलायाः एव उद्भावना वर्तते तर्हि नाट्यशास्त्रस्य द्वितीयोऽध्याये यथा रङ्गमञ्चनिर्माणस्य प्रेक्षागृहनिर्माणस्य चर्चा वर्तते तदा वास्तुशास्त्रस्य वास्तुकलायाः एव संकेतः उल्लेखः एव दृश्यते। अनन्तरम् अस्मिन् नाट्यवेदे वर्तमान संदर्भे लोकधर्मित्वं नाट्यधर्मित्वम् एव द्वौ भेदौ स्तः। यथा वर्तमान समये लोकनाट्यपरम्परा अस्ति। अस्माकं राज्ये एव नाचा वर्तते, उत्तर प्रदेशे नौटंकी अस्ति, महाराष्ट्रे तमाशा अस्ति। एतदर्थं एतत् सर्वं लोकनाट्यम् एव, लोकधर्मित्वं नाट्यधर्मित्वं च। अनेन एव सट्टकस्य उद्भावना वर्तते, यथा राजशेखरेण कर्पूरमञ्जर्याम् एव उद्भावितं यत्। अनन्तरम् अस्मिन्नेव नाट्यशास्त्रे वर्तमान एव अभिनयस्य या चर्चा वर्तते, कथम् अभिनयः एव कर्तव्यः। यथा कस्मिन्नपि प्रेक्षागृहे रङ्गमञ्चस्य निर्माणं कथं विकृष्टः आयताकारः, यथा वर्तमान समये आज जो हम प्रेक्षागृह में अभिनय करते हैं तो आज प्रतिध्वनि होती है, क्यों? उस तरह के रंगमंच का निर्माण नहीं होता जैसा बताया गया है। अयं नाट्यवेदः एव यज्ञरूपः, नाट्यं यज्ञम् एव वर्तते। एतदर्थं नाट्यस्य आरम्भात् एव पूर्वं रङ्गदेवतायाः पूजनस्य परम्परा नाट्यशास्त्रे अस्ति। अस्तु तावत्। अनन्तरम् अस्य एव भावस्य, अस्य एव संकेतस्य विस्ताराय अहं मन्ये यत् वक्तॄणां मुखात् एव अस्याः भावनायाः विस्तारः यदि भवति तर्हि सर्वम् एव नाट्यत्वं प्रतिभाति। एतदर्थम् इत्युक्त्वा अहं विरमामि। अग्रे सारयतु महाभागः। धन्यवादाः। भवतीभिः उत्तमम् इदानीं व्याख्यानं क्रियमाणः। गौरवा वर्तते, भाति च। इतोपि अस्माकं गुरुवर्याः आसन्, येषां स्मृतौ एतद् व्याख्यानमाला प्रचलति, तेषां विषये अहं वच्मि किञ्चित्। यद् एते आचार्याः गुरवः श्रीनिवास संस्कृत महाविद्यालये पाठयन्ति स्म।
तदानीं तत्र एवमेव 30 छात्राः वयं तत्र आसन्। तत्र व्याकरणशास्त्रे कथं प्रवेशः स्यात् सरलतया तस्मिन् विषये बहु परिश्रमः कृतवन्तः अस्माकम् आचार्याः गुरुवर्याः। व्याकरणशास्त्रे विना तत्र तेषाम् उक्ति आसीत् यद् बिना रटेहो पूरा ज्ञान इति। अर्थात तत्र किं स्मारणं ते न कारयन्ति स्म। अर्थात रटिये मत एवं वक्ष्यन्ति, यतोहि तत्र सरलतया प्रवेशं कारयन्ति ते। एकं लघु तैः भवति स्म धातुपाठस्य कृते। अतः तादृशाः गुरवः अस्माभिः न लब्धाः कुत्रापि। आभारते वयं परिभ्रम्य दृष्टवन्तः। तत्र तिरुपतौ, वाराणस्यां, यतोहि भवन्तः जानन्ति एव वाराणस्यां कीदृशाः विद्वांसः राजन्ते, परन्तु लघु सिद्धान्तं पाठयन्तु भवन्तः यदि उच्यते चेत् कोऽपि न पाठयन्ति। वैयाकरण सिद्धांत कौमुदी अथवा भूषणसारः इतोपि मनोरमा इत्यादि ते पाठयन्ति, परन्तु लघु सिद्धान्तं पाठयन्तु अथवा सरलतया कथं वयं जानीमः इत्यस्मिन् विषये कोऽपि न वक्ष्यन्ति, वदन्ति स्म। परन्तु तत्रापि इतोपि लखनऊ मध्ये गतवान् अहं। तत्रापि तादृशाः विद्वांसः न लब्धाः। इतोपि लखनऊ जातम्, इतोपि भोपाल परिसरे मया दृष्टं, तत्रापि न लब्धाः। इतोपि किं वा तिरुपतौ, दक्षिण भारते तिरुपति यद् वर्तते नगरं, तत्रापि विद्यायाः राजधानी इति वक्तुं शक्यते। तत्रापि तादृशाः ये सरलतया पाठयेयुः तादृशाः विद्वांसः न लब्धाः। इतोपि किमुच्यते, बहवः परिसराः अथवा विश्वविद्यालयाः सन्ति, ते केवलम् उच्च कक्षायाः कृते एव पाठयन्ति। ये सरलतया ये बालबुद्धिः भवति तेषां कृते कोऽपि न पाठयन्ति। परन्तु एतादृशाः विद्वांसः भवने सति अपि सरलतया लघु सिद्धान्तं पाठयन्ति स्म। तदेव तस्मादेव तेभ्यः एव वयं उपकृताः स्मः। अतः एव वयं सर्वे कृतज्ञाः। कदापि वयम् अस्माकं गुरूणां यद् ऋणं वर्तते तस्माद् वयं कदापि न उऋण भविष्यामः। परन्तु तेषां स्मृतौ वयम् एकादश्यां तिथौ प्रत्येकस्याम् एकादश्यां तिथौ एतद् व्याख्यानमाला वयं चालयामः। तस्य नाम अस्ति स्वामी श्री श्री निवासाचार्य स्मृति व्याख्यानमाला इति।
अतः तादृशाः विद्वांसः आसन् अस्माकं गुरुवर्याः। इतोपि अस्मिन् विषये विस्तरेण अस्माकं मित्रमणयः आचार्याः सन्ति। अस्माकं मुकेश चौबे महाभागाः, सः हिंदी भाषायां सरलतया अस्माकं गुरुवर्याणां विषये इदानीं वक्ष्यन्ति। तान् अहं प्रार्थये यदि समयः लभ्यते चेत् आगत्य वदन्तु इति। एते अस्माकम् आचार्याः संगठन सचिवाः वर्तन्ते। यदि समयः चेत् अवश्यं वदन्तु अस्माकम् आचार्याणां विषये। तथा यदि अस्माकं विद्वांसः समागताः चेत् सूचयन्तु इति प्रार्थये। मित्रमणयान् तत्र अधीतवन्तः अस्माकम् अग्रजाः ज्येष्ठ गुरुभ्राता अस्ति। ये अस्मान् व्याकरणं पाठितवन्तः सरलतया, येषां स्मृतौ एतत् व्याख्यानमाला भवति तस्मिन् विषये किञ्चित् तेषां यद् सरल व्यवहारः तस्य सदचरित्रं यदासीत्, कथं भवन्तः तत्र ज्ञानं लब्धवन्तः तस्मिन् विषये किञ्चित् वदन्तु। ततः परं वयं विरमामः। महत् सौभाग्यं वर्तते यत् अधुना तेषां गुरूणाम् आचार्याणां महापुरुषाणां पुण्यस्मृतौ आचार्याणाम् इयं व्याख्यानमाला सभायां समायोज्यते। संस्कृत शिक्षा सेवा संस्थान द्वारा यद्यपि अयं कार्यक्रमः संचाल्यते, तथापि विशेषरूपेण अस्माकं गुरवः अहं यद्वदामि तेषां विषये मम कृते संस्कृतक्षेत्रे संस्कृतजीवने यः कश्चन नूतनः अभिनव प्रकल्पः यतः आरब्धः तत्तु अस्ति अस्माकं गुरूणां कृपा एव। यतो हि यावान् कालः यदर्थं यस्मिन् मठे मंदिरे विद्यालये वा यापितवन्तः तत्कालं संस्मृत्य अहम् अमृतकालः इति वक्तुं शक्नोमि। आदौ यदा अहं बाल्यकालादेव संस्कृत शिक्षायां प्रथम वयसि यत्र गुरूणां सन्निधे गतवान्, तदा अस्माकं गुरवः यथा रूपेन्द्रवर्याः वदन्ति, अध्ययनस्य कृते रटनस्य आवश्यकता न भवति, अध्ययनस्य कृते आवृत्तिः आवश्यकता वर्तते। अतएव पारंपरिक ये विद्वांसः भवन्ति ते आचार्याः गुरवः अस्माकं काश्याम् अधीतवन्तः। अतएव काश्याम् अधीत्य तेषां मनसि ते वदन्ति स्म, यदा अहं काशीं गतवान् तदा बहवः विद्वांसः एवं वदन्ति, अधुना एवं व्याकरणशास्त्रम् अध्ययनाय अत्र आगतवन्तः सर्वे छात्राः, ते लघुसिद्धान्त कौमुदीं किमर्थं पठिष्यन्ति, लघुसिद्धान्तकौमुदीं पठित्वा आगच्छन्तु, तदनन्तरम् अहं प्रौढमनोरमां पाठयिष्यामि चेत् कश्चन एवमपि अधुनापि बहवः छात्राः तादृशाः न भवन्ति यत्
कौमुद्यां तेषां प्रवृत्तिः। यतोहि यदि कौमुदी नायाति चेत् वृथा भाष्ये परिश्रमा, चेत् कौमुदीं विना प्रौढमनोरमायाः महाभाष्यस्य वा अन्येपि विषयाणां अस्माकं वैयाकरणानां शास्त्राणां का स्थितिः स्यात्। एतत् सर्वं मनसि निधाय अस्माकं गुरुकल्पाः गुरुवर्याः मनसि एवं विचारितवन्तः, यावान् कालः अहम् इह संसारे स्थास्यामि तावत् लघु सिद्धांत कौमुदीं सम्यक्तया पाठयिष्यामि। तेन शास्त्रस्य प्रवेशः अथ च अग्रेपि शास्त्रे तेषां रुचिः वर्धेरन् इति अभिप्रायः वर्तते। व्याकरण शास्त्रस्य प्रवेशाय तेषां कश्चन प्रकल्पः वर्तते, स एव प्रकल्पः वर्तते पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदी। तर्हि पाणिनीय प्रवेशं कृत्वा ते वदन्ति स्म अधुना शास्त्र प्रवेशः जातः, अधुना अग्रे स्वयमेव काश्यां गत्वा पठन्तु इति। शास्त्र प्रवेशः यावत् न भवति तावत् कदाचिदपि वयम् अग्रे पठितुं न प्रभवामः। अतएव अस्माकं गुरवः महान् कश्चन प्रयत्नः कृतवन्तः, तेषामेव फलितांशेन वयम् आत्मानम् अहं मन्ये, यत्किमपि अहं जाने, यत्किमपि अहं वदामि तत् गुरु कृपया एव। अहं साक्षात् तेषां सन्निधे गुरूणां सन्निधे अधीतवान्। ते वदन्ति स्म अष्टाध्यायी जगन्माता। यदि अष्टाध्यायी ग्रन्थस्य नैन्तर्येण आवृत्तिः स्यात् चेत् शास्त्रपूर्वके प्रयोगे अभ्युदयस्तत्तुल्यं वेद शब्देन इति महाभाष्यकारस्य यद् वचनं वर्तते, तदनुगुणेन वेद मंत्राणां यत् पुण्यमस्ति तत् प्रातः कालेनैव अष्टाध्यायी आवृत्ति सत्यां धातुपाठस्य आवृत्ति सत्यांच संपूर्ण संसारस्य शब्दानां समावेशः तत्र भवति इति। अतएव स्वस्मिन्नेव सन्निधौ ते आचार्याः धातुपाठम् अष्टाध्यायी ग्रन्थं च पाठयन्ति अथ च दर्शयन्ति स्म। अयं छात्रः पठति न वा, यद्यपि तेषाम् अत्यंत व्यस्ताः यत् विषयाः भवन्ति तथापि ते व्यस्तीभूताः आचार्याः प्रति छात्रम् आहूय स्वस्मिन् सन्निधौ पाठयन्ति स्म। तादृशाः गुरुवर्याः अस्माकं गुरु आचार्याः विद्या स्मृतौ यत् अस्माकं बुद्धौ अद्यापि अवतिष्ठते विराजन्ते इति अहं मन्ये। महान् शुभावसरः वर्तते यत् तेषामेव विशेष स्मृतौ ते एतादृश वैष्णवः आसन्। भवन्तः एवं न वक्तुं शक्नुवन्ति, यदा ते आत्मानं तथा उष्णम् अनुभवन्ति स्म तदापि ते तद् व्यजनं न चालयन्ति। तादृशाः अनुभव भूताः आचार्याः आसन्। अर्थात् सुखेन तेषां वासः अस्माकं शरीराय महत् कष्टाय भवति इति तेषाम् इच्छा आसीत्। अतः शिष्यानपि तथैव वदन्ति प्रपाठयन्ति स्म यत् आत्मानम् अधुना सुखीं नात्मानं तत्र स्वीकुर्वन्तु इति। तेन स्वयमेव एवमेव दुःखं सोढ्वा छात्रान् प्रेरयन्ति स्म इति अहं वक्तुं शक्नोमि। अतएव तादृशाः गुरुचरणाः अस्माकं सर्वदा अग्रेपि न केवल छत्तीसगढ़ राज्ये आभारते एतेषां गुरूणां विजयः स्यात्, विजयतेतराम्। तस्मात् एव एतेषां स्मृतौ विशेषरूपेण श्री श्रीनिवासाचार्य स्मृति व्याख्यानमाला छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन आयोज्यते। भवतां समेषां मोबाइल मध्येपि तेषां चित्रम् अधुना प्रदर्श्यते, भवन्तः द्रष्टुं शक्नुवन्ति। तेषामेव आशीर्वादेन वयं सर्वे एकीभूताः, वयं सर्वे विभिन्न विषयेषु चर्चिताः। अधुना अग्रेपि छत्तीसगढ़ राज्ये संस्कृतस्य तेषाम् आशयः आसीत्, यदा अहम् इतः गमिष्यामि वा
यत् कुत्रचित् भवन्तः पठित्वा आगमिष्यन्ति छत्तीसगढ़ राज्यं प्रति, तर्हि छत्तीसगढ़ राज्ये संस्कृतस्य विकासाय कश्चन विचारः क्रियताम् इति तेषां मनसि विचारः आसीत्। तद् विचारमेव अधिकृत्य अस्य संस्थानस्य वा अस्य प्रकल्पस्य वा रचना विचारश्च वा संजातः। अतएव तेषाम् आशीर्वादेन संस्कृत कार्यमपि अग्रे भवेयुः, भविष्यति च भवितारः। एतत् सर्वं मनसि निधाय अयं प्रकल्पः समाचरितः। अहं सर्वेभ्यः छात्रेभ्यः तेषां शिष्येभ्यश्च शुभकामनां प्रयच्छामि यत् आचार्याणां महती कृपा वर्तते यत् संस्कृत सेवायां वयं निरताः भवामः। अतएव अविलंबेन इतोपि ये सन्ति तेषां, यतो हि तेषां यदि पुण्यस्मृतौ तेषां वाचनमपि यदि भवति तद्वदेव अस्माकं महत् पुण्यं तद्वदेव मिलति यथा व्याख्यानस्य श्रवणाय मिलति इति। अतएव वाक् पुष्पाञ्जलि समर्प्यर्थम अस्य कार्यक्रमस्य विशेषतः उद्देश्यं वर्तते। अतएव एतत् सर्वं गुरुचरण कमलेषु अहं सकार्तज्ञं निवेदयामि, प्रणमामि च आचार्यान् गुरुवर्यान्। धन्यवादाः। धन्यवादाः। इदानीं विश्रामवेला जाता, अतः इदानीम् अहम् अद्यतनीयाः वक्त्रयः किम् आसन्, अस्माकं मातृकल्पाः अद्यतन यद् वर्तमान संदर्भे नाट्यशास्त्रस्य समुपयोगिता इत्यस्मिन् विषये विस्तरेण यद् अस्मान् समुद्बोधितवत्यः तासां कृते अहं तथा च अस्माकं संस्थानस्य पक्षतः भूयो भूयः धन्यवादान् व्याहरामि। इतोपि अत्र अस्माकं मित्रमणयः सन्ति, अस्माकं संस्थानस्य छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य सचिववर्याः सन्ति, तेषां कृते अपि अहं हृदयेन धन्यवादान् व्याहरामि। इतोपि अस्माकं संगठन सचिवः सन्ति, अस्माकं मित्रमणयः विद्वांसः मुकेश आचार्य महाभागाः, तेषां कृते अपि अहं धन्यवादान् व्याहरामि। इतोपि आमुखपटल माध्यमेन एस गेमिंग इति लिखितं वर्तते, तस्य कृतेपि धन्यवादं वितनोमि। अग्रे अस्माकं सन्ति संजय महाभागाः, तेषां कृते अपि अहं भूयो भूयः धन्यवादान् व्याहरामि। अस्माकं भगिन्यः सन्ति निर्मला महोदयाः, तेषां कृते अपि अहं धन्यवादान् व्याहरामि। चोवालाल महोदयः, इतोपि राजेश कुमार महोदयः, दिव्य इतोपि अस्माकं सन्ति हनी इति नाम अत्र वर्तते, तेषां कृते अपि अहं भूयो भूयः धन्यवादान् व्याहरामि। अस्माकं मित्रमणयः अग्रजाः सन्ति, परम विद्वांसः बुद्धिमन्तः धीमन्तः शिवेन्द्र महोदयाः सन्ति, एतेषां कृते अपि धन्यवादान् वितनोमि। अग्रे सन्ति अस्माकं अग्रजाः मुंगेली क्षेत्रे येषां कीर्तिः प्रथिता वर्तते, तादृशाः परम विद्वांसः व्याख्यातारः सन्ति। संस्कृतस्य श्रीमन्तः धीमन्तः विद्यावारिधयः रामबाबू मिश्रवर्याः, तेषां कृते अपि अहं भूयो भूयः धन्यवादान् व्याहरामि। अत्र दक्ष महोदयाः सन्ति, रतन सिंह महोदयाः सन्ति, इतोपि विकास महोदयाः सन्ति, इतोपि मन्ये विशाल महोदयाः सन्ति। एतेषां कृते अपि अहं भूयो भूयः धन्यवादान् वितीर्य इदानीं विरमामि। धन्यवादाः। इदानीं
अस्ति विरामकालः, अतः भवन्तः सर्वे स्वकीय ध्वनिविस्तारकं समुद्घाट्य मंगल पाठं कुर्वन्तु। तथा च शान्तिपाठं, लघुशान्तिपाठं वयं सर्वे कुर्मः। तदनन्तरं वयं एतस्मात् विरमामः। सर्वे समुद्घाटयन्तु। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखात् भवेत्। ओम शांति शांति शांति। सर्वेभ्यो नमस्कारः।